साक्षान्मूलप्रमाणाय विष्णोरमिततेजसे आद्याय सर्ववेदानां यजुर्वेदाय नमो नमः। हरि ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वात्प्रथमात्यतिष्ठदसङ्गुलं पुरुष एवेदगुं सर्वं जद्भूतं च भाव्यं उतावृतवस्ये सानो जदन्नेन तिरोहति एतावानस्य महिमा त्वज्यायांश्च पुरुषः पादोषप्यशवा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत् पुरुषः पादोस्येह भवतु पुनः ततोऽपि गमङ्गरामसनसने अभि ततो विराडजायत विराजो अधिपुरुषः सजातो अत्यर्च्य तपश्चात् भूमिमथो पुरा तस्माद्यज्ञात् सर्वभूताः संभृतं त्रिखराज्यं पशुंस्तांश्चक्रे वायव्यानारण्या ग्राम्याश्चरे तस्माद्यज्ञात् सर्वभूतरिचाः सामानि जनिरे छन्दागुंसि जनिरे तस्माद्यजुस्तस्मादजायत तस्माद्दस्वा अजायन्त एके चोभयादताः गावो हजनिरे तस्मात् तस्माज्जाता अजावयः तञ्जन्यम्बरैक्योक्षन् पुरुषं जातमरतः तेन देवा अयजन्त साध्य ऋषयश्च चेत्पुरुषं व्यदधुः कतिधाप्यगलवयन् मुखं किमस्यासीत् किं बाहु किमूरुपादा उच्येते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तस्य वैश्यः पदागुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीर्ष्णोद्यौः समवर्तत पद्भ्यां भूमिर्दिशाः श्रोत्रा तथा लोकान् अगलवयन् यत्पुरुषेण हविषा देवाजन्मतन्वत वसन्तोऽस्यासीदाज्यङ्घ्रिगम इदमः सार्धभिः सप्तास्यासन् परिहयश्रीः सप्तासामिधाः कृताः देवाजनन्तन्वाना अवदनन् पुरुषं वसुम जगेन जन्मयजन्तदेवास्तानि धर्माणि प्रधान्यासन्न ते हनाकं महिमानः सदन्तजला पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृताः पृथिव्यैरसाश्च विश्वकर्मणः समावर्तताग्रे तस्य त्वष्टापि दधरूपमेति तन्मर्त्यस्य देवत्वमाजानाग्रे वेदाहमेतं पुरुषं महान्तमाद्यवर्णन्तमसः परस्तात् तमेव विदिवाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्रह्मं जनयन्तो देवा अग्रे तद्ब्रुवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे श्रीशते लक्ष्मीस्य पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्याप्तं षण्निखाणमुम्म सर्वलोकं इखाण। हरि ओम।